वर्णां हरणे सवर्णतरस्रजां चन्द्रां हरणमयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं मनमगामिनीं यस्यां हिरण्यं वन्देयं गामस्सम्पुरजानः अस्वोर्वां व्रतवत्यास्तिनानप्रवादिने सृजां देवेमुपप्रये श्रियत्मा देवेति सदा कां सस्मिता हिरण्यप्राकारा जलान्ते तप्तां दर्वयान्ते पदमे स्थितां पद्मवर्णां तामिहावप्पये श्रियां जलान्ते श्रियां लोके देवजस्तामुधारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेणास्यतां त्वां प्रणे आदित्यवर्णे तव वनस्पतस्तव वृक्षादविलवः तस्य फलानि फलानि दत्तामहेतुमां देवतककीर्तस्य मनिनाथः प्राणप्रबोधोऽस्मि रात्रेऽस्मिन् कीर्तिविद्यं ददातु मे त्वप्तिवादां मलां ज्येष्ठ मलक्ष्मीनास्तयाम्यः अभातिमजवद्यं च सर्वा निर्नुदमे गृहाण गन्धद्वारां धराधरश एत्तवद्वां करेदिने ईश्वरीं सर्वभूतान तामिहावप्पये स्त्रिया काममागादिं वाजः सत्यमजयमहे वधोनां वरावमन्यस्य महस्नेदयतां यदाः कर्तमेन प्रजाबोधामहेदां भवकर्तमा श्रियां वास्तयमे कुले मातरां वदममालिने आपस्कृदाः तदग्धानि तिक्लेरवनमे गृहे निजदेवीर्मातरं श्रियां वास्तयमे कुले आद्रां पुष्करणीं वस्ने पिङ्गलां वदममालिने चतरां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यक्करणीं यस्तिं सुवर्णां हेममालिनीं सौर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदलक्ष्मीं मनवगामिनीं यस्यां हिरण्यं प्रभालं गावो दास्यास्वान् विन्देयं पुरजानः यस्वते प्रयतो भोद्वाजुहुज्यानजवनवः सोक्तां पञ्चदधरजञ्ज स्त्रीकामस्तदयञ्जवहे मनवप्रिये वनभजनायताक्षे वैश्वप्रिय वैश्वमनानगोले ततवानवदमं महजं तिरस्वाः पदमानने पदमानने पदमोर पदमाक्षे पदमुदं भवः तनमे वरदवनमाक्षेन साक्ष्यमुदवाम्यः अस्वधाये गोधाय धनधाये महाधने धनं वेत्वदगां देवी सर्वगामाक्ष्यवहितः पौत्रपौत्रधनं धान्यं हस्य तवानस्वरेरदा प्रजानां भवति माता आयसमान्तं करोतु मे धनमगणधनं सौर्याननं वजा धनमिन्द्र बृहस्पतिर्वर्णधनमस्लिनाः वैनते यतो मां पिबद विगिरः सोमं धनस्य दामिनो मह्यं ददातु सोमिनः न क्रोद्धो न जमासर्यं न लोभो न सुवामतिः भवन्ति कृतपोऽन्यानात्मजामिनः सरजिजनिलयधराजहस्ते भवनधरान्दतगन्धमाय गावेः भगवति हरिवल्लभे अनाख्यैर्भवनभानगरत्पथेन मय्या विष्णुवदनेष्टभां देवी माधवे माधवप्रिया लक्ष्मीं प्रियतगें भूमे नमाम्यश्च्युतवल्लभा महा
लक्ष्मीत विद्महे वसुधवतनेत धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्तमस्त्रेदस्य क्रीडयति विस्तुतः हृदयश्रियगोत्राश्च श्रीधीर्देवतामदः ऋणरोगा अरिदारिद्र्यामापक्षुतममत्यवः वयसोगमनस्ताभानश्चन्दोममधर्मदाः यासापदमुरस्तभ्यपदकनिकटर्वत्मवर्धायताक्षीः गम्भीरावर्तनवेस्तनवर्णविनाथो प्रवस्तोदरेयाः लक्ष्मीर्ध्येभ्यैगजेभ्यैमनिगजभरिजयस्नाविक हेमगम्भीः देत्यं सावदमहस्त वरदमग्रहः सर्वमाङ्गल्यैक्ताः सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्नाव सर्वदा द्वाराङ्कुशो वातमभीतिमोत्रां करैव हन्त्यं गमनासनस्तां वारार्यकोटि प्रतिमां त्रिनेत्रां भजेहमार्जं जगदीश्वरेदा श्रीवरजस्वमायस्वमारा जमाविधाक्षाममानं महीयते धनं धान्यं पशं वहगे अग्निलाभं ददनं वत्सरं दीर्घमायाः ॐ सक्तमिवदितो नामनन्दो यत्र लीनमनजावादमग्रजाः अत्रास्सखाय रक्ष्यामि जानदेवत्रेषा लक्ष्मी अग्निः जानिवाजीः जातवेदस्वनभवसोमवरादि यतद्निरः विवेलाः शरत्परतरतिर्गाणि विश्वा नामेवनन्दा ओङ्करिदानिगिनिः पावगानः सरस्वति वाजे वाजे विभरवाजिने वदे यज्ञं वस्त्वरियावसः ॐ श्रीं कमलकमलालये प्रसीद प्रसीद श्रीं ॐ श्रीं ह्रीं क्लीं कमलकमलालये प्रसीद प्रसीद श्रीं ह्रीं क्लीं महालक्ष्मी नमः ॐ धां भीं धं धर्कते पतिनीं भां भीं बम्बागरेश्वरी क्रां क्रीं क्रों कालिकादेवी विस्सां श्रीं श्रूं मे शुभं कुरुः ओंकाररूपिण्ये जं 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 जध्वनात्रिणे ब्रां भ्रीं भ्रूं भैरवे भद्रे भवानी ते नमो नमः ॐ आं कां चां तां तां यां सां ऐं दों हां सां विदागरं विदागरं टोटयादित्यं कुरकुर स्वाहा पां पीं ॐ पार्वती पूर्णां थां कीं ठुं केसरे तदा सां श्रीं सुं सप्तसती देव्या मन्त्रसिद्धिं कुरुस्व मे ॐ सर्वबाधाविनिर्मुक्तो धनधान्यसुतं मृतः मनुष्योमप्रसादेन भवस्यति न सञ्जयः ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवारात्रे स्वः स्वाहा नमोऽस्तु ते जगत्त्वां देवी चामुण्डेय यभूतादिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तु ते सर्वभूतेषु शक्तिरूपेण स्थिता नमस्तस्यै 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 नमो नमः ॐ या देवी सर्वभूतेषु विद्यारूपेण स्थितः नमस्तस्यै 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 नमो नमः ॐ या देवी सर्वभूतेषु लक्ष्मीरूपेण स्थिता नमस्तस्यै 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 नमो